तनियाम सम्पां सुन्तव चरणपङ्खेरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनम् शौरि कथमपि सहस्रेण शिरसाम् हरः भजति भसितो धूलनविधिम् तनीयां सम्पां सुन्तव विरिञ्चि विरिञ्चिस्सञ्चिन्वन् विरचयति विकलम् वहत्येनं शौरि कथमपि सहस्रेण शिरसां हरः भजति भसितो धूलनविधिम् शिवः युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवम् देवो न खलु कुशलस्पन्दितुमपि अथ स्त्वामाराध्याम् हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्य प्रभवति शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अत हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति